COVID-19 पुस्तकस्य आत्मवृत्तान्तः. Introduction. Autobiography as a form of literature was not as popular in ancient Sanskrit literature as it is in modern languages, but autobiography is accepted as a form in the modern Sanskrit literature. Still, however, such autobiographies are not written as great works, but many autobiographies are written in the form of small essays. Such autobiographies sometimes delineate one's experience in real life. Some imaginary autobiographies are written as the symbol of rich literature. In the present lesson, the autobiography of a book covering the aspects like what are the forms of works, that is books, which group of readers love or like which form of books, what is the desire of the book, is presented in simple Sanskrit language. The book has here imagined its 4 forms in reference to 4 different kinds of book lovers. The readers may think anything about the books, but what the book itself thinks about the readers is the center of this autobiography. Here the reality presented is that amongst the readers who love the textbooks as works, especially children, may have different ideas about a book. But the only idea that a book has about child readers is that the knowledge that is stored in it gets transferred into the child's reader's mind and remains there. अद्यत्वे महान्तो जनाः स्वानि चरितानि स्वयमेव लिखन्ति. अहं पुस्तकम् अपि महाजनोयेन गतः स पन्थाः इति नियमम् अनुसरामि. महान्त इव स्वकीयचरितलेखने प्रवृत्तो भवामि. पूर्वमहं ताडपत्राणां संग्रहरूपः ग्रन्थः भवामि स्म. ताडपत्ररूपे मयि छिद्रेमेकं विरच्य तस्मिन् सूत्रं प्रवेशयन्ति स्म. ततः ताडपत्रसमूहस्य उपरि सूत्रं वेष्टयन्ति स्म. तस्मिन् वेष्टिते सूत्रे ग्रन्थि बान्धतां मम ग्रन्थां प्रसिद्धिं गतम्. अद्यत्वे अहं वृक्षसम्भूतानां कर्गजानां संग्रहरूपं पुस्तकम् अस्मि. तथापि मयि कर्गजानाम् अक्षराणां विचाराणां च ग्रथनं भवितीति विचार्य जनाः अद्यतेरपि ग्रन्थः इति मम नामकरणं स्वीकृतवन्तः. एवमहं ग्रन्थनाम्ना पुस्तकनाम्ना च प्रसिद्धकोऽस्मि. अत्रातहं पुस्तकनाम्ना आत्मनः कथां कथयामि. मयि प्रत्यङ्गः बहवः शब्दाः भवन्ति, तथापि सामान्यतः निःशब्दम् एव वर्ते. परं यदा मां जनाः पठन्ति तदा अहं निःशब्दम् अपि सशब्दं सतस्पष्टं वदामि. यद्यपि अहं स्वयं सग्रन्थि, तथापि वाचकान् निग्रन्थीन् करोमि. पाठ्यपुस्तकं, मार्गदर्शिका, शब्दकोशः, सन्दर्भग्रन्थः इत्यादीनि बहूनि मे रूपाणि. पाठ्यपुस्तकरूपे मयि बालानां, मार्गदर्शिकारूपे मयि परीक्षार्थिनां, शब्दकोशरूपे मयि अनुवादकानां, सन्दर्भग्रन्थरूपे च मयि संशोधनकर्मणि रतानाम् अध्यापकानां परमा प्रीतिः भवति. यद्यपि एते चत्वारोऽपि जनाः मयि प्रीतिं कुर्वन्ति, तथापि बालानां प्रीतिः मत्कृते मनोहरा अनुभूयते. अतः बालानां प्रीतिं मनसि कृत्वा स्वकीयान् अनुभवान् वर्णयामि. बालानां कृते अहं प्रतिवर्षं नवं रूपं धृत्वा उपस्थितं भवामि. यतो हि प्रतिक्षं मदीयं भिन्नं रूपं प्रवर्तते. यदा नवीनस्य सत्रस्य प्रारम्भो भवति तदा बालाः माम आपणतः कृत्वा संगृहीतः सादरं नयन्ति. तत्र ते मां नवीनानि वस्त्राणि आवरणानि परिधापयन्ति. तदुपरि स्वकीयं नामाङ्कनं कुर्वन्ति. तेन मया सह तेषां सम्बन्धः शिलालेख इव सुस्थिरो भवति. तत्सवे मां स्यूते स्थापयन्ति. सूते स्थितम् अहं यथा पूर्वं निःशब्दं तिष्ठामि. दिनारम्भे स्यूतस्थितं मां बाला विद्यालयं नयन्ति. यथा श्रवणः पित्रो स्कन्धमारोप्य अवहत्, तथा ते मामपि स्वकीयं स्कन्धमारोप्य सुखेन विद्यालयं वहन्ति. एवं प्रतिदिनं विद्यालयपर्यन्तं मदीया यात्रा सुखेन पूर्णा भवति. विद्यालये पुनः वैविध्यम् अनुभवामि. अत्र केचन बालाः
मा सावधानेन मनसा पठन्ति मद्गन ज्ञानं मनसि स्थापयन्ति केचन मा बहुमूल्यं रक्तमेव हस्तयोः रक्षन्ति तेषां हस्तकमलयोः अहं सम्पूर्ण सुखमनुभवामि तथापि सन्तोषं नानुभवामि यतो हि ते मयि स्थितस्य ज्ञानस्य लाभं न स्वीकुर्वन्ति ग्रन्थरहितः कश्चित् जिज्ञासुः बालः मित्रं मा याचते परं कृपणः अशो दुर्योधनः युधिष्ठिराय राज्यमिव न ददाति कश्चित् च ददाति येत कर्णस्य कवचकुण्डलमिव महता हर्षेण ददाति केचन मा परीक्षासाधनमिव कल्पयन्ति केचन च मा केवलं ज्ञानसाधनमिव परिकल्पयन्ति केचन स्नेहवशात् केचन नियमवशात् अपरे च प्रदर्शनवशात् मा स्वेन सह विद्यालयम् आनयन्ति केचन छात्राः स्नेहनियम प्रदर्शन विरक्ता मह्यं सर्वथा मुक्तिं प्रदाय विद्यालयम् आगच्छन्ति किं कथयामि मदिष्ये वाचकाः भिन्नां भिन्नां मति धारयन्ति परं मदीया तु एका एव मतिः सा च मध्वन शब्दार्थकं ज्ञानं वाचकानां मनसि सुप्रतिष्ठितं भवेत् मनसि प्रतिष्ठितं च तत् ज्ञानं दुःखमुक्तयते सुखाय च परिकल्पेत इति।